नमः सर्वेभ्यः। लघुसिद्धान्तकौमुद्याः अभ्यासवर्गे समेषां स्वागतम्। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहम् पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्। अद्यतन अभ्यासाः सन्ति उच्चारणस्थानानाम् एवञ्च आभ्यन्तरप्रयत्नानाम्। ये वक्तुमिच्छन्ति हस्तमुन्नयन्तु, अहम् आह्वयामि। कलावती सुंदरम महोदय। अनम्यूट कृत्वा वदन्तु। इट् ऋटुरशानां मूर्धा, सो मूर्धा उच्चारणस्थानं मूर्धा। मूर्धा। द्वितीय इच् इचुयशानां तालु, सो तालु उच्चारणस्थानं तालु। धन्यवादः। ऋतु थैंक यू। अग्रिमः कृतिका भगिनी। कृतिका यस्। अहम् अत्र अनम्यूट करोमि, स्वयं भवतां पक्षे अनम्यूट कुर्वन्तु। नमस्ते नमस्ते। अहं श्रीराम। कृतिका अपि अत्रैव अस्ति। अस्तु। अहं मूर्धा, ऋटुरसानां मूर्धा। ऋटुरसानां मूर्धा। सम्यक्। मूर्धा। अस्तु। चतुर्थः लिटुलशानां दन्ताः, सो लु दन्ताः। दन्ताः। लिटुलसानां दन्ताः, लकारस्य दन्ताः भवन्ति। धन्यवादः। लक्ष्मी दुड्डु, लक्ष्मी भगिनी। नमस्ते महोदय। भ उपद्मानीयानाम् ओष्ठौ, उच्चारणस्थानम् ओष्ठौ। ओष्ठम्। ओष्ठौ। ओष्ठौ। ओके। धन्यवादः। धन्यवादः। यतोहि ओष्ठद्वयम् अस्ति, अतः ओष्ठौ इति भवति। अस्तु, धन्यवादः। अग्रिमः लता अनन्तकृष्ण महोदय। लता महोदय। नमस्ते। नमस्ते। श्रूयते? आमां श्रूयते। ऐ कण्ठतालु, एतैतोः कण्ठतालु। कण्ठतालु, एदैतोः कण्ठतालु। कण्ठतालु, ऐकारस्य कण्ठतालु। कण्ठतालु। धन्यवादः। लीलावती भगिनी। नमस्ते, श्रूयते वा? नमस्ते। आं श्रूयते। न्यामाणानां नासिका च इत्युक्ते कण्ठ नासिका च। कण्ठः नासिका, सम्यक्। नकारस्य कण्ठः नासिका अपि भवति। सम्यक्। महालक्ष्मी बालाजी भगिनी।
अकुह विसर्जनीयानां कण्ठः अतः हकारस्य स्थाने कण्ठः भवति। कण्ठ अकुह विसर्जनीयानां कण्ठ इत्यतः हकारस्य कण्ठ। वकारस्य दन्तोष्टम्। अस्तु वकारस्य दन्तोष्टम्। वकारस्य दन्तोष्टं भवति। ममता भगिनी सेल्फ नोटेड अनम्यूट करोतु। भगिनी अनम्यूट करोतु। ओदौतोष्टो कण्ठोष्टम् ओदौतोः कण्ठोष्टं। कण्ठोष्टं। धन्यवादः। अग्रिमः मुरली महोदय। मुरली महोदय, मुरली एन। यस मैम। वदतु। अकुह विसर्जनीयानां कण्ठः। कण्ठः खकारस्य यस कण्ठः। यस थैंक यू मैम। गणेशन महोदय एन गणेशन। श्रूयते वा? श्रूयते। षकारः ऋटुरसानां मूर्धा। ऋटुरसानां मूर्धा अतः स्थानं मूर्धा। मूर्धा ऋटुरसानां मूर्धा इत्यतः षकारस्य मूर्धा। मकारः वदतु महोदय, क्षम्यताम्। मकारः यमयनानां नासिका च प्लस् उपद्मानीयानाम् ओष्ठौ। सो नासिका प्लस् ओष्ठौ। ओष्ठौ प्लस नासिका। सम्यक्। धन्यवादः। अग्रिमः पद्मा आर। पद्मा भगिनी। पद्मा भगिनी अनम्यूट कृत्वा वदतु। लिटुलसानां दन्ताः तत्र सकारस्य दन्ता। ऋतुलसानां सकारः ऋतुरसानां दन्ताः सकारस्य दन्ताः। धन्यवादः। पद्मश्री भगिनी। हरि ओम्। यकारः ईचो यशानां तालु अतः तालु। कारस्य तालु। धन्यवादः। अत्र समूहेतरपदं चिनुत। अत्र भिन्नं किमस्ति इत्युक्त्वा किमर्थं भिन्नम् अन्येभ्यः कथं भिद्यते इति वक्तव्यम्। प्रज्ञा तेजस्वी भगिनी। श्रूयते वा? आम्। ऐकारः समूहेतरपदः अस्ति। कण्ठतालुस्थानम्। अन्ये ओष्ट्याः अस्ति। अन्ये ओष्ट्याः। ऐकारः भिन्नः, अन्ये ओष्ट्याः। अन्येषां स्थानम् ओष्ठौ भवतः। धन्यवादः।
प्रवीणा चौहान, प्रवीणा भगिनी। ह श श ड श is भिन्न श तालु अन्यः मूर्धना मूर्धा मूर्धन्यः। शकारः भिन्नः भवति, अन्ये मूर्धन्याः अन्ये वर्णाः मूर्धन्याः भवन्ति। अग्रे वदामि अग्रे न अस्तु वदतु अग्रिमः। तृतीयः अहं वदामि वदतु। आम् आ ओ ह घ ओ भिन्न अस्ति कण्ठोष्ठौ अन्य तु कण्ठः ओकारः भिन्नः अस्ति, अन्ये कण्ठ्याः सन्ति बह्व्यः। धन्यवादः, सम्यक्। राधिका भगिनी, राधिका वखारिया। राधिका भगिनी वदतु। नमस्कारः। नमस्कारः। यम म प अंग य प भिन्न अस्ति पकार अन्ये नासिका च नासिकाया अन्ये अनुनासिकाः पकारस्य सर्वेषामपि स्थानं किम् अस्ति? सर्वेषां नकार प औष्ठ किं नासिका नासिका नासिका। सो पकारः भिन्नः अस्ति, अन्ये सर्वेपि अनुनासिकवर्णाः। नासिकायाः एक उच्चारणमपि अस्ति, अन्ये अनुनासिका। धन्यवादः। रमा भगिनी, रमा रामचंद्रन। हरि ओम्। हरि ओम्, नमस्ते। श्रूयते वा? आं श्रूयते। लु थ न ध नकारः समूहेतरपदमस्ति। किमर्थम् इत्युक्ते नकारः अन्ये सर्वे दन्त्याः नकारः दन्तनासिक। उत्तमम्। अन्ये दन्त्या नकारः भिन्नः अस्ति। किमर्थं? सर्वेपि दन्त्याः, परन्तु नकारस्य नासिका अपि अस्ति। दन्तः नासिका च। धन्यवादः। पुनः एकं वदामि वा? छ श ह य ह इति समूहेतरपदम् वर्णः अस्ति। कण्ठ्यः हकारः कण्ठ्यवर्णः, अन्ये तालु अन्ये तालव्याः। सम्यक्। हकारस्य कण्ठः अस्ति, अन्ये तालव्याः। धन्यवादः। रमा कल्याणी भगिनी। हरि ओम्। रमा कल्याणी भगिनी वदति वा? हरि ओम्।
रामनाथन आर् रामनाथन महोदय। सेल्फ म्यूटेड अस्ति, अनम्यूट कृत्वा वदतु। न स लूतूलसानां दन्ताः न नासिका च। नासिका च। भिन्नः कः भिन्न, किं पदं भिन्नम् अस्ति? न भिन्नः। नकारः। सम्यक्, नकार भिन्नः। धन्यवादः। नकारः भिन्नः। किमर्थम्? अन्ये दन्त्याः नकारस्य नासिका अपि अस्ति। दन्ताः नासिका च। रामनाथन, यस रामनाथन महोदय। यस रामनाथन। हरि ओम्। हरि ओम्। ड इति अहं मन्ये। ककारं ककारं हकारं सर्वे कण्ठः। ड इति मूर्धाः, अन्ये कण्ठः। कण्ठ्याः। सम्यक्। ढकारः मूर्धा, भिन्नः वर्णः, अन्ये कण्ठ्याः। धन्यवादः। ऋकार रेप ऋकार ठकार लिकारः भिन्न, अन्ये अन्ये मूर्धाः। अन्ये मूर्धन्याः, अन्ये वर्णाः मूर्धन्याः। धन्यवादः। अत्र भिन्नः अस्ति लकारः, अन्ये सर्वेपि मूर्धन्याः। मूर्धा इति स्थानं भवति, तेषां वर्णानां मूर्धा स्थानं भवति, ते मूर्धन्याः। यथा कण्ठ्याः, तालव्याः, तथा मूर्धन्याः। शारदा भगिनी, शारदा जी। शारदा भगिनी। नमस्ते नमस्ते नमस्ते। इम् इब् इन् इन्। अत्र बकारः ओष्ठौ, अन्ये नासिका च। हकारः भिन्नः, यतोहि अन्ये अनुनासिकाः। अन्ये सर्वेपि नासिका अपि भवति। धन्यवादः। तावता कोऽपि प्रश्नाः सन्ति वा? अस्तु, अग्रे गच्छामः। एतस्य पद्यस्य विवरणं वर्गे अभवत् वा न जाने, तथापि अत्र ओष्ठ्यवर्णानां प्रयोगः अत्र नास्ति अस्मिन् पद्ये। भगिनी अग्रे वदिष्यति एतस्मिन् विषये विशेषः कः इति। आभ्यन्तरप्रयत्नः। सरस्वती महोदय। ईषद्विवृतम्। ईषद्विवृतः। सम्यक्। ईषद्विवृतः। विवृतः इत्यपि साधु, विवृतम् इत्यपि साधु एव।
उभयथापि वक्तुं शक्यते। प्रयत्नः इत्युक्ते विवृतः, प्रयतनम् इत्युक्ते विवृतम्, उभयथापि वक्तुं शक्यते। धन्यवादः। सरिता जोशी महोदय। सरिता भगिनी। अन्म्यूट् कृत्वा वदतु। शिखर महोदय, शिखर गौर। जकार इति स्पृष्टम्। स्पृष्टः चकारः किमर्थं स्पृष्टः? अत्र स्पृष्टं प्रयत्नं स्पर्शानां। स्पर्शानां चकारः स्पर्शः वा? सम्पूर्ण सम्यक् स्पर्शः भवति। भवन्तः पठितवन्तः कादयोमावसानाः स्पर्शाः, वर्गीयव्यञ्जनानि स्पर्शाः भवन्ति, तेषां स्पृष्टः प्रयत्नः। शिवसुब्रह्मण्यन मीनाक्षी सुंदरम। शिवसुब्रह्मण्यन महोदय। यस मैडम। लकारः अन्तस्थः, अतः ईषत् स्पृष्टम्। ईषत् स्पृष्टः उत्तमम्। यवरल अन्तस्थः अन्तस्थः ईषत् स्पृष्टः प्रयत्नः। ईषत् स्पृष्टम्। उमादेवी भगिनी। नमस्ते भगिनी। नमस्ते। नमस्ते। वर्गीय व्यंजना आदयोमावसानाः स्पर्शः इति स्पृष्टः भवति। स्पृष्टः स्पृष्टः इति स्पृष्टः भवति। स्पृष्टः भवति। उषा लक्ष्मणन। उषा भगिनी। नमस्ते भगिनी। यकारः अन्तःस्थानम्, अतः ईषत् स्पृष्टः भवति। ईषत् स्पृष्टः। ईषत् स्पृष्ट यकारः अन्तःस्थः भवति, अतः ईषत् स्पृष्टः। ईषत् स्पृष्टः प्रयतः। धन्यवादः। अग्रिमं वदामि वा? अस्तु वदतु। ऐकारः स्वरः स्वराणाम् अतः विवृतः। विवृतः विवृतः प्रयत्नः। अस्तु धन्यवादः। वासुदेवन नायर महोदय। वासुदेवन। सकार ईषत् विवृतः। ईषत् विवृतः। किमर्थं? सकार ईषत् विवृतः एव। ऊष्मणा ईषत् विवृतः। ऊष्मणा ईषत् विवृतः प्रयत्नः। वीणा भगिनी। नमस्ते भगिनी। नमस्कार। लृ ल अच् वर्णः विवृतः प्रयत्नः। विवृतः लृ इति नास्ति भगिन्या पूर्वमेव उक्तमस्ति। ल इति भवति स्वरः विवृतः प्रयत्नः। धन्यवादः।
वेङ्कटकृष्ण वेङ्कटकृष्ण महोदय। भगिनी आ इति विवृतः संवृतः च वा? संवृतः इत्युक्ते ह्रस्व अकारस्य यदा प्रक्रिया व्याकरणप्रक्रिया यदा भवति तदा विवृतः भवति, यदा प्रयोगः यदा क्रियते उच्चारणं तदा संवृतः भवति। अतः विवृतः अथवा संवृतः द्वयमपि भवेत्। मया विवृतः इति लिखितं, परन्तु एतत् जानन्तु भगिनी एतस्मिन् विषये वक्ष्यति विस्तृतरूपेण, परन्तु प्रक्रिया समये व्याकरणप्रक्रिया समये विवृतः यदा नाम रेडिमेड if it is a part of any word, that is the final form during pronunciation उच्चारण समये संवृतः भवति, तावत् मात्रं ज्ञातं। विवृतः अथवा संवृतः भवति। भगिनी गते प्रश्ने समूहेतरपदं चिनुता इत्यस्ति खलु? तत्र पञ्चमः प्रश्नः अस्ति। तत्र न इति अनुनासिकः च इति तत्र अचिनोत् खलु? पञ्चमः प्रश्नः। तत्र ल इत्यपि शक्यते खलु? ल इति दन्ताः स्वरः अन्ये तवर्गस्य वर्णाः इत्यपि लेखितुं शक्यते खलु? न शक्यते, परन्तु अत्र उच्चारणस्थानदृष्ट्या एव भेदः समूहेतरपदम् इति तया दृष्ट्या अस्ति। अतः ल इत्यस्यापि दन्ताः एव, परन्तु स्थानदृष्ट्या नकारस्य नासिका भवति, अतः नकारः भवति। नाम एवं स्वराः व्यञ्जनानि तादृशदृष्ट्या पश्यामः चेत् लकारः भवितुम् अर्हति। उच्चारणस्थानदृष्ट्या यदि पश्यामः नकारस्य नासिका अपि अस्ति, अतः नकारः। अस्तु अस्तु अस्तु, धन्यवादः। विजयलक्ष्मी भगिनी, विजयलक्ष्मी आर। नमस्ते भगिनी। नमस्ते। प तु व्यञ्जनं, स्पृष्टः। स्पृष्टः कारस्य व्यञ्जनम्, अतः स्पृष्टः प्रयत्नः। धन्यवादः। अत्र अस्ति अभ्यासः समानस्थान आभ्यन्तरप्रयत्नः। यत्र उच्चारणस्थानम् आभ्यन्तरप्रयत्नः समानः अस्ति वा अथवा कः भेदः इति वक्तव्यम्। अमित त्रिपाठी महोदय। अमित महोदय। नमो नमः महोदय। नमस्ते। नमस्ते महोदय। आभ्यन्तर प्रयत्नं समानम् अस्ति। ह्रस्वस्य वर्णस्य प्रयोगे संवृत, ह्रस्वस्य वर्णस्य प्रयोगे संवृतम् अस्ति ह्रस्वकारः। प्रक्रियायां दशायां तु विवृतमेव। स्थानं समानम् अस्ति वा? स्थानं समानम् अस्ति, कण्ठः अस्ति। कण्ठः। प्रयत्नः
प्रयत्नः विवृतम् अस्ति। विवृतः उभयोः अपि विवृतः किल? ह्रस्वस्य वर्णस्य प्रयोगे यदा भवति तदा तु संवृतम् एव, प्रक्रियादशायां तु विवृतमेव। परन्तु अत्र नाम यदा भगिन्या उक्तं यदा इफ् इट् इस् अ पार्ट् आफ् अ वर्ड् तदा एव तदा संवृतं भवति। अत्र तु व्याकरणप्रक्रिया नाम इफ् इट् इस् जस्ट् अ लेटर् यदा केवलं वर्णमात्रं भवति तदा तु विवृतमेव भवति। अतः अत्र विवृतः एव अत्र समानमेव अस्ति। स्थानं कण्ठः, प्रयत्नः विवृतः। धन्यवादः। अर्णा भट्टाचार्य महोदय। अर्णा महोदय वदन्तु। हरि ओम्। हरि ओम् महोदय, अनम्यूटेड अस्ति, न श्रूयते परन्तु। हरि ओम्, वदन्तु। हरि ओम्। अस्तु, तर्हि स्थानं द्वयोः कण्ठौ कः आभ्यन्तरप्रयोगे का स्पृष्टवर्णः किन्तु ह ईषद् विवृतः वर्णः। ईषद् विवृतः, सम्यक्। सो अत्र स्थानम् आभ्यन्तरप्रयत्नः समानः नास्ति, न स्थानं समानं कण्ठः, प्रयत्नः भिन्नः। ककारस्य स्पृष्टः, हकारस्य ईषद् विवृतः। सम्यक्, धन्यवादः। भुवनेश्वरी भगिनी, भुवनेश्वरी शंकर। आं भगिनी, नमस्ते। न इति उत्तरं किमर्थम् इत्युक्ते शकारः स्थानं भिन्नः भवति। प्रयत्नं ईषद्विवृतम् इति समानम्। समीचीनं। न स्थानं तु भिन्नः, तालु मूर्धो, प्रयत्नः समानः। ऊष्मणाम् ईषद् विवृतः, ईषद् विवृतः। चंद्रा भगिनी, चंद्रा जयकुमार। चंद्रा भगिनी, सेल्फ म्यूटेड अस्ति, अनम्यूट कुर्वन्तु। डीएन उमा भगिनी, अग्रिमम्। उमा भगिनी, सेल्फ म्यूटेड अस्ति, किञ्चित् अनम्यूट कृत्वा वदतु। श्रूयते वा? उमा भगिनी वदतु, श्रूयते। तकार दकार अस्ति, तकार दकार तालुः, सारी इट इज दन्ताः स्थानं, तकार दकार अभ्यन्तर इत्युक्ते वर्गीय व्यञ्जनानि, सो समानः भवति। समानः, सो उत्तरम् आं वा न वा? आम्। स्थानं दन्ताः, प्रयत्नः स्पृष्टः।
स्पृष्टः सारी स्पृष्टः इति सेम् वदतु समीचीनं धन्यवादः दीपा शंकर महोदय नमस्ते मैम नमस्ते ऋ द्वयोः स्थानं ऋकारस्य मूर्धन्यः भवति ऋकारस्य दन्ताः आभ्यन्तरप्रयत्नः द्वयोः समानं भवति विवृतम् अस्ति उत्तरं न सम्यक् न इति भवति द्वयोः स्थानं भिन्नं मूर्धा लकारस्य दन्ताः भवन्ति आभ्यन्तरप्रयत्नः उभावपि स्वराः सः विवृतः अग्रिमः गीता चंद्रशेखर य व प्रयत्नः समानः ईषत् स्पृष्टः स्थानः भिन्नः तालु य तालु व दन्तोष्ठम् समीचीनं स्थानं भिन्नं यकारस्य तालु वकारस्य दन्तोष्ठं प्रयत्नः ईषत् स्पृष्टः अन्तस्थाः सः ईषत् स्पृष्टः धन्यवादः गोदाश्री लक्ष्मी नरसिंहन महोदय नमस्ते भगिनी नमस्ते एदैतोः कण्ठतालु स्थानं प्रयत्नं विवृतं स्वराः अतः आम् उत्तरं समीचीनम् आम् इति स्थानं प्रयत्नः उभावपि समानम् नाम स्थानं कण्ठतालु प्रयत्नः विवृतः धन्यवादः धन्यवादः भगिनी ज्योति कण्णन् महोदय नमस्ते भगिनी नमस्ते ल तु लसानां दन्ताः अतः समानस्थानं समानस्थानं एकनिमिषं प्रयत्नः ल विवृतं ल लकारस्य ल तु लसल् ईषत् स्पृष्टं स ईषद् विवृतम् अतः प्रयत्नः भिन्नः स्थानं दन्तः समानः प्रयत्नः भिन्नः लकारस्य अन्तस्थाः इत्यतः ईषत् स्पृष्टः सकारः ऊष्माणः अतः ईषद् विवृतः अस्तु धन्यवादः कलावती सुंदरम महोदय हेलो आं श्रूयते भगिनि आम् ओष्ठौ स्पृष्टं स्थानं ओष्ठौ प्रयत्नं स्पृष्टं प्रयत्नः स्पृष्टः स्थानं समानं स्थानम् ओष्ठौ प्रयत्नः स्पृष्टः वर्गीयव्यञ्जनानि अतः स्पर्शाः स्पृष्टः प्रयत्नः आम् तालु विवृतं स्थानं तालु प्रयत्नः विवृतः किमर्थं विवृतः प्रयत्नः प्रयत्नं विवृतं स्वराः अतः स्वरः अतः विवृतः धन्यवादः अत्रापि आमेव स्थानं धन्यवादः
स्थानं तालु प्रयत्नः विवृतः। अभ्यासाः समाप्ताः। यदि प्रश्नाः सन्ति चेत् Lalita Ganesan Mole, 10th question, should we write Murdha, Nasika Cha also? Which one, which 10th question? Lalita Ganesan Mode, which one? 10th question? It's a mistake. Sorry, it's a mistake. It is the previous one. Grihakaryam Samuhetara Padam. It is instead of writing not Murda, instead of writing Ngamaganana, you have to write only Oshtava. What? In that Anunasika alone you have to write. One second. Samuhetara Padam. 10th one, Samuhetara. Ma bha na na. Ma bha na na. Anye anunasikaha. So should we write only Oshtau plus Nasika. Tatapi samyakya. Oshtau plus Nasika. Samichinam. That's what I wanted to write. Also, instead of Murda was by mistake I wrote. It is Oshta only I wanted. Yeah. You can, yes, you can write Oshtau plus Nasika. Yes. Okay. Thank you. नाम किमर्थम् एकः प्रश्नः अस्ति किमर्थम् अनुनासिकाः इति लिखामः इति नासिक उच्चारणसमये नासिकायाः अपि अस्ति अतः अनुनासिकाः इति लिखामः केवलं नासिका इत्यपि लेखितुं शक्यते Nakara is Danta plus Nasika or Dantaha plus Anunasika. It is Dantaha plus Nasika ityeva. विसर्गस्य प्रयत्नः किम् विसर्गस्य प्रयत्नः विषये भगिनीं पृच्छामः not sure meanings in English was sprishta ishat sprishta etc. Sprishta I think Bhagini would have explained it. Sprishtaha is it touches. Sprishtaha prayatnaha. The effort where it is the tongue touches. Sprishtaha ityukte touching. Sparshaha. Sprishtaha prayatnaha is the effort where it is getting touched. Ishat sprishtaha nam. Ishat nam is slightly. It is slightly touching. Vivritaha nam open. It is completely open.
ईषद् विवृतः नाम स्लैट्लि ओपन् तदेव। Should Upadmani and Jihva Mulya mandatory when we get a letter combination of P, K? यदा काकः पिकः काकः पूजति इत्यस्ति तत्र उपध्मानीयः एव भवति जिह्वामूल्यः इट् इस् कम्पल्सरी। अस्तु अग्रिमकक्षायां मिलामः। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहम्। पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्। धन्यवादः।